श्रीललितापञ्चरत्नं प्रातः स्मरामि लितावदनारविन्दं बिम्बाधरं मृतलमौक्तिकशोविनाशम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मृतं मृगमधोज्ज्वलपालदेशं प्रातर्भजामि लिताभुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलीपल्लवाढ्याम् माणिक्यहेमवलयाङ्गदशोपमानां पुण्ड्रेषु चापकुसुमेषु श्रुणानां प्रातर्नमामि ललिताचरणारविन्दं भक्तिष्ठदाननिरतं भवसिन्धुपोतं पद्मासनादिसुरनायकपूजनीयं पद्मां कुशध्वजसुदर्शनलाञ्छनाड्यम् प्रातहस्त्वे परशिवां ललितां भवानीं त्रयन्तवेत्यविभवां करुणानवद्यां विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरी निगमवाङ्मनसातितूरां प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्बवीति जगतां जननी परेति वाग्देवतीति वचसा त्रिपुरेश्वरीति यः श्लोकपञ्चकमिदं ललिताम्बिकाया सौभाग्यदं सुललितं सौ पठति प्रपाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम्